राम हरे राम हरे राम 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 हरे राम हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 गुरुदेव ओव गुरुदेवदत्ता

సద్గు సా సాయనా మారాజ కే అన తులా తే కజరే స్వాలే అనంత తులా తే కజరే నమాలే సమస్కార स्मरावे मणिताद्वदा नित्यभावे उरावे तरिबात्रिषादिभावे तरावे जगताय ताता नमस्कारशास्ताङ्गश्री शावया सन्तलीला दिशेयाज्ञालोका परिजो जनाला पर्यन्तरि ज्ञानकैवल्यदाता नमस्कार साङ्गीसायि नाद बलादन्महामानवाच नरा सार्धका सादनि भूतसा च दरु सायि प्रेमा कलाया हन्त नमस्कार తరే <t> మారి यनालं तदानां जनानां स्वदाश्रितानां स्वक्रियाणां समुदारनादं कलौ सम्भवन्तं कामेश्वरं सर्वगुरुसायनालम् सदा एव वृक्षाय साधयन्तं नमामीश्वरं सद्गुरुं सायिनालं सदा वृक्षस्य तस्यादि सफल्यादिदेवं नृणां पुरुतां भुक्तिमुक्ति प्रदन्तं नमामीश्वरं सद्गुरुं सायिनालम् अविस्तुतेशानवः प्रभावम् अहम् बावनीनम प्रसन्नं मवावम् नमामिश्वरं सद्गुरुम सईलागम सताविश्रमा सदा सर्जनैः संस्कृतं धनं मद्भिमोदलं भक्तभद्राजन्तं नमामीश्वरं सद्गुरुं सायिनारं राजनमाध्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं कामे पुनीता प्रमोहम् नमामि ईश्वरं सद्गुरुं साइलागमं श्री साइलैच कृपानिदे हिरंध्रं सर्वार्थसिद्धिदायकं स्मरत्पातादरजप्रभा मतूलं दाताविवक्तअक्षमः सद्वाक्यशरणं श्रुत्राञ्जलिपुट सम्प्रार्थितोऽस्मिन् प्रभोच्चायि परेशपादा कमलानाचरण्यं मम साईरूपतरारागोत्तमम् भक्तकामाविभूद्रुमं प्रभुं माये चिन्तयाम्यहे महर्निषु मुदा सर्वदा सुप्रथमं प्रकाशं कृपात प्रबन्धवसायनादीयपादाब्जसमाश्रितानाम् स्वच्छायया तापमपाकरोतु उपासनादैव दशायिनादा स्मयन्मयोसाना सुन्दं रमेन्मनो मे तव पादयुग्मे भृङ्गो यदाब्जे दर्शनात् क्षमस्व सर्वानपरा श्री प्रसीदशाीश सद्गुरोदया श्रीसायिनाद चरणामृत पूर्णचित्ता तत्पाद सेव भक्त्या संसारजन्य दुरितौ कैवल्यदाम परमं समवाप्नुवन्ति स्तोत्रमेतत् पटे भक्त्या

धर्म सनातन आवते कदा आसितकल्पन सीता आसितकल्पन श्रया मे प्रियेदानंदुरो साय ना महाराज जय राजा विराज सायिता शेर महाराज नाजय जय